अथाष्टादशोऽध्यायः श्रीशुक उवाच अथ कृष्णपरिवृतो ज्ञातिभिर्मुदितात्मभिः अनुगीयमानो न्यविशत् व्रजं गोकुलमण्डितम् व्रजे क्रीडतोरेवं गोपालच्छद्ममायया ग्रीष्मो नामर्तुरभवन् नातिप्रेयाच्चरीरिणां स च वृन्दावनगुणैर्वसन्त इव लक्षितः यत्रास्ते भगवान् साक्षात् रामेन सह केशवः यत्र निर्झर निर्ह्राद निवृत्तस्वन जिल्लिकं शश्वत्तच्चीकरर्जीष द्रुममण्डलमण्डितम् सरित्सरप्रस्रवणोर्मि वायुना कह्लारकञ्जोत्पलरेणुहारिणा न विद्यते यत्र वणौकसांदवो निदागवह्न्यर्कभवो ते शाद्वले अगाधतो य हृदिनीतट्टोर्मिभि द्रवत्पुरेश्या पुलिनै समन्ततः न यत्र चण्डांशुकरा विशोल्बणा भुवोरसं शाद्वलितं च गृह्णते वनं कुसुमितं श्रीमन् नदचित्र मृगद्विजं गायन्मयूरभ्रमरं कूजत्कोकिलसारसं क्रीडिष्यमाणस्तत्कृष्णो भगवान् बलसंयुतः वेणुं विरणयन् गोपैर् गोधने संवृतो विशत् प्रवालबर्हस्तबकस्रधातु कृतभूषणाः प्रवालबर्हस्तबकस्रधातु कृतभूषणाः रामकृष्णादयो गोपा नृतुर्युयुधुर्जगुः कृष्णस्य नृत्यत केचिज्जगु केचिदवादयन् वेणुपाणितले शृङ्गैः पशशं सुरथापरे गोपजाते प्रतिच्छन्नो देवा गोपालरूपिणः ईडिरे कृष्णरामौ च नटा इव नटं नृप ब्राह्मणैरलङ्घनै क्षेपैरास्फोटनविकर्षणैः चिक्रीडतुर्णियुद्धेन काकपक्षधरौ क्वचित् क्वचिन्नृत्यत्सु चान्येषु क्वचिन्नृत्यत्सु चान्येषु गायकौ वादकौ स्वयं शशंस तुर्महाराज साधु साध्वितिवादिनौ क्वचित् बिल्वै क्वचित् कुम्भैः क्वच्चामलकमुष्टिभिः अस्पृश्यनेत्रबन्धाद्यैः क्वचिन्मृगखगेहया
क्वचिच्च धुरप्लावैर्विविधैरुपहासकैः कदाचित् स्पन्दोलिकया कर्हि चिन्नृपचेष्टया एवं तौ लोकसिद्धाभिः क्रीडाभिश्चेरतुर्वणे नद्यद्रिद्रोणे कुञ्जेषु काननेषु सरस्सु च पशुंश्चारयतोर्गोपैस्तद्वने रामकृष्णयोः गोपरूपे प्रलम्बोगात् असुरस्तज्जिहीर्षया तं वेद्वानपि दाशार्हो भगवान् सर्वदर्शनः अन्वमोदत तत्सख्यं वदं तस्य विचिन्तयन् तत्र पाहूय गोपालान् कृष्णप्राह विहारवित् ये गोपा विहरिष्यामो द्वन्द्वे भूय यथायथम् तत्र चक्र परिवृढौ गोपाराम जनार्दनो कृष्णसङ्घट्टिन केचित् आसन् रामस्य चापरे आचेरुर्विविधा क्रीडा बाह्यवाहकलक्षणाः यत्रारोहन्ति जेतारो वहन्ति च पराजिताः वहन्त बाह्यमाणाश्च चारयन्तश्च गोधनम् बाण्ढीरकं नाम वटं जग्मुः कृष्णपुरोगमाः रामः सङ्घट्टिनो यर्हि श्रीरामवृषभादयः क्रीडायां जयेनस्तांस्तान् ओः कृष्णादयो नृप उवाह कृष्णो भगवान् श्रीरामानं पराजितः वृषभं भद्रसेनस्तु प्रलम्बो रोहिणीसुतम् अवेशह्यं मन्यमानः कृष्णं दानवपुङ्गवः वहन् द्रुततरं प्रागात् अवरोहणत परम् तमुद्वहन् धरणीधरेन्द्रगौरवं महासुरो विगतरयो निजं वपुः स आस्थितपुरटपरिच्छदो बभो तडिद्युमाणूढुपतिवाडिवाम्बुदः निरीक्ष्य तद्वपुरलमम्बरे चरत् प्रदीप्तद्रभ्रुकुटीतटोग्रदंष्ट्रकं ज्वलच्चिकं कटककिरीटकुण्डलत् द्विषाद्भुतं हलधर एष दत्र सत् अतागतस्मृतिरभयोरिपुम्बलो विहाय सार्थमिव हरन्तमात्मनः रुषाहनच्छिरसे दृढेन मुष्टिना सुराधिपो गिरिमिव वज्ररंहसा स आहतः सपदि विशीर्णमस्तको मुखाद्वमन्रुधिरमपस्मृतोऽसुरः महारवं व्यसुरपतत्समीरयन् गिरिर्यथा मघवत आयुधाहतः
दृष्ट्वा प्रलम्बं निहतं बलेन बलशालिना गोपा सुविस्मिता आसन् साधु साध्वितेवादिनः आशिषो भिघृणन्तस्तं प्रशशं सुस्तदर्हणम् प्रेत्यागतमिवालिङ्ग्य प्रेमविह्वलचेतसः पापे प्रलम्बे निहते देवा परमनिर्वृताः अभ्यवर्षन् बलं माल्यैः शशं सुसाधु साध्विते इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे प्रलम्बवधो नामाष्टादशोऽध्यायः।